तेजोवारिमृतां यथा विनिमयो यत्तत् सर्गो मृषा धाम्ना स्वेन सदा निरस्तकोऽहं सत्यं परं धीमहि सूत उवाच महीपतिस्त्वत तत्कर्म गर्ह्यं विचिन्तयन् आत्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि एतदभूत् अनन्तरं ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामम् अघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धा इदानीं पुनः स एव वदति ध्रुवं ततो मे कृतदेवहेलनात् इति उच्यते तच्च दुष्कृतम् अपरिहार्य विपत्तिकरम् इति चिन्तयति इदानीं पुनः परीक्षित् वर्तते राजा सः स्वस्मिन् मनसि एव एवं चिन्तां करोति किं करोति मया दुष्कृतं समाचरितं तद्दुष्कृतम् अपरिहार्य विपत्तिकरं तद्विपत्तिं मां प्रति विपत्तिं तद्दुष्कृतं जनयत्येव तां विपत्तिम् अहं परिहर्तुं नैव शक्नोमि इति इदानीं सः आलोचयति ध्रुवं ततो मे कृतदेवहेलना दुरत्ययं व्यसनं न अतिदीर्घात् इति सः एव उच्यते अर्थात् दोषः मया आचार्य समाचरितः आचार्य किं भवान् स्वां दर्शयितुं शक्नोति वा किं मुखं दृश्यते कामेरा ओन् करोतु अय्यो हरे नमः कथयतु कृपया अहं न जानामि एवं आम् धन्यवादः इदानीं सः इदानीं परीक्षित् राजा एवं चिन्तयति स्वस्मिन्नेव मया यत् दुष्कृतम् आचरितं तद् दुष्कृतम् अल्पं न महत्तु दुष्कृतं मया आचरितं यतः असम्प्रज्ञातसमाधिमध्ये स्थितं मुनिं प्रति अहं सर्पस्य प्रक्षेपणेन यत् दुष्कृतम् आचरितं तद् दुष्कृतं न अल्पं महत् वर्तते अतः सः चिन्तयति अत्युत्कटैः पुण्यपापैः इहैव फलमश्नुते इति वचनं प्रसिद्धं वर्तते यदि अत्युत्कटैः पुण्यपापैः अत्युत्कटम् अर्थात अत्युत्कटत्वेन रूपेण यदि अस्माभिः पुण्यम् आचर्यते शीघ्रमेव तत् फलमपि उपलभ्यते एवमेव अत्युत्कटं पापं यदि आचर्यते तर्हि अस्माकं प्रति दोषः अपि पापस्य पुनः दोषः अपि अस्माकं विपत्तिरपि अस्माकं प्रति आपतत्येव अतः इदानीं मया किम् आचरितम् अत्युत्कटं पापम् आचरितम् अतः अत्युत्कटेन अनेन पापेन मम अवश्यं विपत्तिः भवति इति सः आलोचयति पापस्य इहैव फलं भविष्यति अतः सामान्यतः किं भवति मनुष्याणां कृते पुराणेषु किमुक्तम् अस्मिन् जन्मनि यद्यत् पापम् आचर्यते अस्माभिः तस्य पापस्य फलम् इदानीं न भवति आगामिनि जन्मनि अस्माकं तत् पापस्य फलम् उपलभ्यते इदानीं न उपलभ्यते अतः समाजे पद्मावती अतः समाजे बहवः दुष्टाः सन्ति बहवः दुष्कृतं समाचरन्ति परन्तु अस्माभिरालोच्यते एतावत् दुष्कृतं सः करोति
तस्य पापस्य फलं न भवति किल तस्य, परन्तु तत्पुरुषस्य अत्र अस्मिन् देशे अत्रैव जन्मनि तस्य महती कीर्तिः अभिवर्धते, महद्धनम् आगच्छति। एतत् कथं? पुण्यवतां कृते यदि कीर्तिर्भवति धनं भवति तत् समीचीनं, परन्तु पापमाचर्यते अथापि एतेषां कीर्तिः सर्वत्र प्रसृता वर्तते, धनमपि अत्यधिकं वर्तते, सर्वजनानाम् आदरः दृश्यते, कथम् एतत् सङ्गच्छते इति चेत् पुराणेषु एवमुक्तम्। अत्र यद्यद् पापम् इदानीम् अस्मिन् जन्मनि अस्माभिराचर्यते तस्य पापस्य फलम् इदानीमेव न उपलभ्यते। कदा उपलभ्यते? आगामिनि जन्मनि उपलभ्यते। परन्तु परीक्षित् इदानीं वदति तथा न, यदि अल्पं पापं भवति तर्हि तस्य फलम् आगामिनि जन्मनि भवति, परन्तु अत्युत्कटे रूपेण यदि पापम् आचर्यते अथवा पुण्यम् आचर्यते तस्य पापस्य पुण्यस्य वा फलम् अनुक्षणम् इदानीमेव अस्माकम् उपलभ्यते। अतः सः आलोचयति, परीक्षिते मया पुनः अत्युत्कटं पापमाचरितम्, अतः अस्मिन् जन्मनि एव तस्य दुष्कृतस्य फलं मया भोक्तव्यं भवति इति सः वदति। तदेव उच्यते ध्रुवं ततो मे कृतदेवहेलनात् ब्राह्मणस्य विष्णुवादि सर्वदेव प्रतिमात्वात्। अयं ब्राह्मणः यः वर्तते यदि समीचीनः स्यात् स तु ब्राह्मणः, तर्हि विष्णुवादि सर्वदेव प्रतिमात्वं तस्य ब्राह्मणस्य वर्तते। एकादशस्कन्धे एतदुच्यते। भगवतः प्रतिमाः काः इति सूर्योऽग्निः ब्राह्मणो खं ब्राह्मणो मरुत् इत्यादिकम् एकादशस्कन्धे उच्यते। सूर्यः अग्निः ब्राह्मणः गौः एतत् सर्वं भगवतः श्रीकृष्णस्य प्रतिमाः इति उच्यन्ते। चलप्रतिमाः तत्रापि। अतः तदुच्यते ब्राह्मणस्य विष्णुवादि सर्वदेव प्रतिमात्वात्। यदि ब्राह्मणस्य हेलनं क्रियते, ब्राह्मणस्य अवमाननं तिरस्कारः यदि क्रियते, एवञ्च सर्वदेव हेलनमेव भवेत् इत्याशयेन उक्तं मे मया कृतदेवहेलनात्। ध्रुवं ततो मे कृतदेवहेलनात्। देवस्य हेलनं न कृतं किल, देवस्य तिरस्कारः अनेन राज्ञा नैव समाचरितः। ऋषिं प्रति अपकृतवान् किल, दुष्कृतं कुत्र आचरितं? ऋचिक मुनिं प्रति अयं दुष्कृतम् आचरितवान्, देवं प्रति किं दुष्कृतम् आचरितवान् वा? नैव आचरितवान्। परन्तु देवहेलनात् इति कथं भवति इति चेत् ब्राह्मणः देवस्य प्रतिमाभूतः, विष्णुवादिदेवतानां प्रतिमाभूतो वर्तते अयं ब्राह्मणः। यदि ब्राह्मणस्य हेलनं क्रियते, अवमाननं क्रियते, तिरस्कारः क्रियते, तर्हि देवहेलनमेव भवति। अतः अत्र उच्यते मे कृतदेवहेलनात्। देवानाम् अथवा एवं व्याख्यातुं शक्यते, देवहेलनात् इत्यत्र देवाः द्विविधाः। स्वर्गस्थदेवाः अमराः, अमरा निर्जरा देवा इति यदुच्यते ते देवाः। पुनः अन्यः देवः भूदेवः, भूमौ विद्यमानः देवः ब्राह्मणः। अतः एते भूदेवाः इति उच्यन्ते। ते स्वर्गस्थदेवाः, एते भूदेवाः। अतः अत्र देवहेलनात् इति शब्देन देवस्य हेलनं, देवहेलनं कृतं, देवहेलनं येन सः कृतदेवहेलनः। तस्मात्
कृतदेवहेलनात् इति विग्रहवाक्यम् अत्र देवः नाम भूदेवः ब्राह्मणः इत्यर्थः भूमौ विद्यमानः देवः ब्राह्मण एव अतः कृतदेवहेलनात् इत्यस्य अर्थः देवस्य हेलनमपि भवति भूदेवस्य हेलनमपि भवति अतः ततो मे कृतदेवहेलनात् व्यसनं दुरत्ययं व्यसनं ध्रुवं न अतिदीर्घात् इति उच्यते तदेव उच्यते तेन देव अवमाननात् कृतदेवहेलनात् अर्थस्त भूदेव अवमाननात् व्यसनं मम दुःखं नातिदीर्घात् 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 इत्यस्य अर्थः कः अचिरात् शीघ्रमेव इत्यर्थः दीर्घता नास्ति शीघ्रमेव अचिरात् शीघ्रमेव भविष्यति इति शेषः तत्र अस्माभिः वक्तव्यम् ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं तर्तुमशक्यं दुःखं मां प्रति आपतति कदा आपतति नातिदीर्घात् अर्थात् अचिरादेव शीघ्रमेव मम अत्यन्तं महद्दुःखं मां प्रति आगच्छति इति वदति तदस्तु परीक्षित् वदति तदस्तु समीचीनमेव आगच्छतु तद्दुःखं महद्दुःखम् आगच्छति आगच्छतु कामं तदस्तु तद्व्यसनं मे अघनिष्कृताय मया यत् अघम् आचरितं पापम् आचरितं तस्य प्रायश्चित्तरूपेण निष्कृतिः नाम प्रायश्चित्तम् अघनिष्कृताय पापप्रायश्चित्ताय कामम् कामम् अर्थात् पूर्णरूपेण असङ्कोचेन अस्तु भवतु अहं स्वीकरोमि मया यत् पापमाचरितं तस्य प्रायश्चित्तरूपेण मां प्रति यदि महद्दुःखम् आगच्छति तर्हि अहं सोढुं समर्थः भवतु अस्तु तथैव भवेत् मम यतः मया असदाचरितं महात्मनि ब्राह्मणे ऋषि तत्रापि शमीके मया घोरम् अनर्थम् आचरितम् अतः मां प्रति निस्सङ्कोचं महद्दुःखं मां प्रत्यागच्छतु अस्तु तदस्तु कामम् अघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्दा सः वदति पुनः अस्मिन् जन्मनि मया कदापि एतादृशं पापं नैव समाचरणीयं यथा तथा मां प्रति इदानीं महद्दुःखं भवेदेव अनेन दुःखेन कदापि उत्तरत्र मया एतादृशम् असत् नैव आचरणीयम् अतः तद्भवतु नाम पुनः एवम् अद्धा न कुर्याम् कदापि मया न करणीयम् उत्तरत्र तथा भवेत् इति सः अनन्तरं सः तदेव उच्यते निश्चयेन अद्धा इत्यस्य अर्थः कः अद्धा नाम निश्चयेन भवेत् अस्तु इत्यर्थः प्रयोजनान्तरञ्च आह अत्र यथा येन व्यसनेन प्राप्तेन येन दुःखेन प्राप्तेन अहं भीतः पुनः एवमेव ये पुनरेव तादृशं पापम् अहं न कुर्याम् तत्र हे मास्तु मास्तु ब्राह्मणविरोधः हे मास्तु एकदा मया महद्दुःखम् अनुभूतं वर्तते अतः पुनः तादृशब्राह्मणतिरस्कारं कदापि अहं न कुर्याम् इति बुद्धिर्भवेत् मम इति सः परीक्षित इदानीम् आलोचयति एतदर्थञ्च तदस्तु अतः मां प्रति दुःखं भवेत् इति अङ्गीकृतवान् तदेव उच्यते ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात्
तदस्तु कामम् अघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धा इति उक्तम्। ब्राह्मणस्य अवज्ञा विष्णोः अवज्ञैव यतः ततः देवस्य हरेः हेलनात् अवज्ञानात् ध्रुवम् अवश्यं दुरत्ययम् अर्थात् अत्येतुमशक्यं तर्तुमशक्यं व्यसनं महद्दुःखम् अचिरादेव मम भविष्यतु मे भविष्यतु तद्व्यसनं मनसा अहम् अभ्युपगच्छामि इति वदति। अघनिष्कृताय मया यत् पापमाचरितं तादृशपापस्य प्रायश्चित्तरूपेण तद्व्यसनं काममस्तु निरङ्कुशतया अहं पुनः एवं विधम् अगं यथा न कुर्याम् अहं तथा महद्दुःखं मां प्रत्यागच्छतु इति अंगीकृतवान् सः। अनन्तरम् अद्यैव राज्यं बलं वृद्धकोशं ब्रह्म कुलानलो मे दहतु अभद्रस्य पुनर्नमे अभूत् पापीयसी धीः द्विजदेवतासु। पुनः तदेव उच्यते तेन। पुनः किं वदति सः? अद्यैव मम राज्यं बलं रुद्धकोशं प्रकोपित कुलानलः मे राज्यं बलं रुद्धकोशं सर्वं प्रकोपित ब्रह्मकुलानलः दहतु इति उच्यते। अर्थात् ब्रह्म प्रकोपितः वर्तते। प्रकोपितं किं? ब्रह्मकुलमेव, ब्राह्मणकुलमेव अनलः। प्रकोपितञ्च तद् ब्रह्मकुलं, प्रकोपितब्रह्मकुलं, ब्रह्मकुलमेव अनलः, ब्रह्मकुलानलः वह्निः। तादृश अनल वह्निः मे अभद्रस्य मे तदुच्यते। अभद्रस्य दहतु अभद्रस्य इति वर्तते। अभद्रस्य अमङ्गलस्य मे राज्यादिकम् अद्यैव दहतु, इदानीमेव दहतु। यतः द्विजदेवतासु विषयेषु द्विजेषु विषये देवतानां विषये च पापीयसी दीहि मे पुनः नाभूत्। पुनः कदापि मम जन्मनि पापीयसी बुद्धिः देवता विषये, ब्राह्मण विषये, ज्ञानिनां विषये मम एतादृशी बुद्धिः कदापि उत्तरत्र न भूयात्। तथा मम राज्यकोशादिकं सर्वमपि ब्राह्मकुलानलः दहतु इति अत्र उच्यते। व्यत्ययः अनुतापस्य महत्त्वप्रदर्शनाय। अनुतापः अनेन इदानीं प्रकटीकृतः। अनुतापः अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्नमे अभूत् पापीयसी धीः द्विजदेवतासु। अनन्तरम् अत्र किं वर्तते? अद्यैव राज्यं पुनः आन्तरम् एव इत्यभिप्रेत्य न औपचारिकमिदं प्रकोपितब्रह्मकुलमेव अनलः। दाह्येऽपि अलं बुद्धिर्नास्ति इत्यनलः। औहुवा। अनलः इत्यस्य अर्थः कः भोः? अनलः, अनलः नाम अग्निः, वह्निः। अनलः इति वह्नेः अनलः इति नामधेयं कुतः इति मया पृष्टं। कुतः इति चेत् अग्निं प्रति इदानीं काष्ठं प्रक्षिपतु, दहति। ज्ञातं वा? पुनः प्रक्षिपतु, दहति। पुनः प्रक्षिपतु, सकल जगत् स्वीकृत्य प्रक्षिपतु, तत्सर्वं दहत्येव। कः?
वह्निः अतः बहुदाहेपि बहुदाह्येपि अलं बुद्धिः यस्य नास्ति सः अनलः ज्ञातं वा त्रिविक्रम अलं बुद्धिः वह्नेः कदापि नास्ति इदानीं कदापि न पर्याप्तं। यतः इदानीं मां प्रति भोजनं प्रयच्छतु चपाती द्वयं वा त्रयं वा स्वीकरोमि अनन्तरं किं अलम् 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 मया न शक्यते इत्युच्यते परन्तु वह्निः तथा कदापि न वदति एतद् तत् गृहं छत्रं यद्यद्वर्तते तत्सर्वं प्रक्षिपतु सर्वं दहत्येव एवञ्च वस्तु दाहविषये अलं बुद्धिः यस्य नास्ति सः अनलः अलं बुद्धिर्नास्ति अलम् अलम् एतावता अलम् अहं तृप्तः इति बुद्धिः वह्नेः नास्ति अतः तस्य नामधेयं किम् अनलः इति भवति अत्र कश्चन विशेषः वर्तते दृष्टं वा बहुतु दहतु अभद्रस्य पुनः न मे पापीयसी दीहि द्विजदेवतासु मे पुनः न अभूत् इति वर्तते न अभूत् इत्यस्य अर्थः कः भोः त्रिविक्रम अभूत् अभूताम् अभूवन् लुङ्लकारः भूतकाले इदानीं किं वदति सः उत्तरत्र पुनः न भवेत् इति वक्तव्यम् एवं किल पुनः न मे अभूत् इति उच्यते पुनः न मे भवेत् इति वक्तव्यम् अभूत् इत्यस्य अर्थः कः भूतकालप्रयोगः कुतः कृतः अत्र व्यत्यासः कृतः उत्तरत्र एवं मम बुद्धिः न भवेत् इति वक्तव्यम् पूर्वम् एवं बुद्धिः नासीत् इति कथं वदति भोः ज्ञातं वा मया किमुक्तम् अभूत् इति प्रयोगः कालव्यत्यासः कालप्रयोगः प्रतीयते प्रतीयते कुतः न भवेत् इति पूर्वं तथैव उक्तं पश्यतु मे यथा पुनः एवं न कुर्यां समीचीनं तत् अत्रापि तदेव न भवेत् इति वक्तव्यं पुनः एवं पापीयसीधीः द्विजदेवतासु पुनः मे न भवेत् इति वक्तव्यमासीत् न अभूत् इति उच्यते भूतकालप्रयोगः न अभूत् पूर्वं मम न आसीत् इत्यर्थः कथं भवति भोः इति चेत् अयं व्यत्यासः कुतः कृतः इति चेत् अयं व्यत्यासः अनुतापस्य महत्त्वप्रदर्शनार्थम् इदानीम् अनुतप्यते किल मया पापमाचरितं बहु पापमाचरितम् इति पश्चात्तापः वर्तते किल तस्य राज्ञा इदानीं तस्य महत्त्वप्रदर्शनार्थं तत्र कालव्यत्यासः अत्र प्रदर्शितः अतः भवेत् इति कथनकाले अभूत् इत्येव अत्र प्रयोगः कृतः इति ज्ञातव्यम् पुनः अत्र बहु स्वारस्यं वर्तते तत्र द्विजदेवतासु इत्यस्य अर्थः कः द्विजेषु देवतासु एवं किल अथवा द्विजेषु सन्निहिताः देवताः द्विजदेवताः तासु इत्यर्थः द्विजाश्च देवताश्च द्विजदेवताः तासु इत्यपि अर्थः द्विजेषु विद्यमानाः देवताः द्विजदेवताः तासु इति विग्रहवाक्यमपि कर्तुं शक्यते अस्मद् ग्रन्थे द्विजदेव गोभ्यः
द्विजदेव गोभ्यः गोभ्यः द्विजदेव गोभ्यः ओके ओके तदपि भवेत् अनन्तरम् अभद्रः इति वर्तते तासु अभद्रस्य अमङ्गलस्य इत्यर्थः अभद्रस्य इत्यस्य अर्थः कः न तत्र अन्यः अर्थः न विद्यते भाः भाः दीप्तिः येषान्ते अभाः न विद्यते भाः दीप्तिः प्रकाशः येषान्ते अभाः अर्थात् प्रकाशरहिताः अभाः तान् तान् प्रकाशरहितान् जनान् द्राति द्राति कुत्सयति इति अभद्रः एवम् एवञ्च पुनः द्राति कुत्सयति कुत्सयति निन्दयति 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 कर्षणं इति करोति अभद्रः यतः द्राकुत्सायाम् इति धातुः वर्तते द्राति इत्यस्य कुत्सयति इत्यपि अर्थः वर्तते तद्वत् द्राणम् अथवा एवं वक्तुं शक्यते द्राणं द्राणं नाम किम् अज्ञानम् इत्यर्थः अज्ञानं यस्य सः इति वर्तते यतः द्रानिद्रायाम् इति अन्यः धातुः वर्तते द्रानिद्रायां निद्रा नाम अज्ञानं न विद्यते बाः दीप्तिः शान्ते अभाः अभाः तान् द्राणम् अज्ञानं यस्य इत्यपि विग्रहवाक्यं कर्तुं शक्यते पद्मावती गच्छति हरये नमः श्रीकृष्णार्पणमस्तु अस्तु हरे नमः पद्मावती गच्छति इदानीं नैव एतद् गच्छति वा सा गता तस्या पथः बालकेन सह पथः इदानीम् अस्माभिः उत्तरत्र वक्तव्यं वा न वा न जानामि समीचीनं पाठद्वयं श्रुतं भवद्भिः